ॐ तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि सीष्ठाः यजिष्ठो वह्नितमः शोषुचानो विश्वाद्वेषांसि प्रमुमुग्ध्यस्मात् स्वाहा इदमग्निवरुणाभ्याम् इदन्न मम ॐ सत्वं नो अग्ने वमो भवोतीने दिष्ठो अस्या उषसो व्युष्टौ अवयक्षणो वरुणं रराणो वीहिं मृडीकं सुहवो न ईधि स्वाहा इदमग्निवरुणाभ्याम् इदन्न मम ॐ इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके स्वाहा इदं वरुणाय इदन्न मम ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेडमानो वरुणैः बोध्युरुशंसमान आयुः प्रमोषिः स्वाहा इदं वरुणाय इदन्न मम ॐ एते शतं वरुण ये सहस्रं यज्ञः पाशाभितता महान्तः तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यः इदन्न मम ॐ मयाश्चाग्नेस्य न विशस्तिपाश्च सत्यमित्त्वमया असि अयानो यज्ञं वहास्य यानो धेहि भेषजं स्वाहा इदमग्नये अयसे इदन्न मम ॐ उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं शथाय अथावयमादित्यप्रतीतवानागसो अदितये स्यामा स्वाहा इदं वरुणायादित्यायादितये च इदन्न मम ॐ भवदन्नः समनसौ सचेतसावरेपसौ मा यज्ञं हिंसिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्य नः स्वाहा इदं जातवेदोभ्याम् इदन्न मम।